சரி வெங்கி வாய்ப்பா. पतिं विश्वस्यात्मेश्वरगम् पतिं विश्वस्यात्मेश्वरगम् पतिं विश्वस्यात्मेश्वरगम् शाश्वतगम् शिवमच्युतम् शाश्वतगम् शिवमच्युतम् शाश्वतगम् शिवमच्युतम् नारायणं महाज्ञेयम् नारायणं महाज्ञेयम् विश्वात्मानं परायणम् विश्वात्मानं परायणम् नारायण परं ब्रह्म तत्त्वं नारायणः परः नारायण परो ज्योतिः नारायण परो ज्योतिः आत्मा नारायणः परः यच्च किञ्चित् जगत्यस्मिन् दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायण स्थितः अनन्तमव्ययं कमिगम् समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोश प्रतीकाशगम् हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्यान्तु नाभ्यामुपरि तिष्ठति हृदयं तद्विजानीयात् विश्वस्यायतनं महत् सन्ततगं शिराभिस्तु लम्बत्या कोशसन्निभम् तस्यान्ते सुशिरगं सूक्ष्मम् तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निः विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन् आहारमजरः कविः सन्तापयति स्वं देहम्
देहम् आपादतलमस्तकम् तस्य मध्ये वह्निशिखा तस्य मध्ये वह्निशिखा तस्य मध्ये वह्निशिखा अणीयो ऊर्ध्वा व्यवस्थितः अणीयोर्ध्वा व्यवस्थितः अणीयोर्ध्वा व्यवस्थितः अणीयो ऊर्ध्वा अणीयोर्ध्वा अणीयोर्ध्वा व्यवस्थितः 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 मीलतो यदमध्यस्था नीलतो यदमध्यस्था नीलतो यदमध्यस्था विद्युल्लेखे बभास्वरा विद्युल्लेखे भास्वरा विद्युल्लेखे भास्वरा नीवारशुगवत्तन्वी नीवारशुकवत्तन्वी नीवारशुकवत्तन्वी पीताभा स्यात्तनुपमा पीताभास्यान्तनुपमा पीताभास्यान्तनुपमा पीताभा स्यात्तनुपमा पीताभास्यान्तनुपमा पीताभास्यान्तनुपमा तस्या आशिखाय मध्ये तस्याशिखायां मध्ये परमात्मा व्यवस्थितः परमात्मा व्यवस्थितः परमात्मा व्यवस्थितः स ब्रह्म स शिवः सेन्द्रः स ब्रह्म स शिवस्येन्द्रः स ब्रह्म स शिवस्येन्द्रः सोऽक्षरः परमस्वराट् सोऽक्षर परमस्वराट् सोऽक्षर परमस्वराट् नारायणस्थितो व्यवस्थितश्चत्वारि च नारायणस्थितो व्यवस्थितश्चत्वारि च ऋतगं सत्यं परं ब्रह्म ऋतगं सत्यं परं ब्रह्म ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् पुरुषं कृष्णपिङ्गलम् पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षम् ऊर्ध्वरेतं विरूपाक्षम् ऊर्ध्वरेतं विरूपाक्षम् विश्वरूपाय वै नमः विश्वरूपाय वै नमः विश्वरूपाय वै नमः ॐ नारायणाय विद्महे नारायणाय विद्महे ॐ नारायणाय विद्महे वासुदेवाय धीमहि वासुदेवाय धीमहि वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् तन्नो विष्णु प्रचोदयात् विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि प्रवोचं यः पार्थिवानि विममे रजागंसि यो अस्कभायदुत्तरगम् यो अस्कभाय दुरुदरगम् यो अस्कभाय दुरुदरगम् सदस्तं विचक्रमाणः सदस्तं विचक्रमाणः सदस्तं विचक्रमाणः त्रेधोरुगायो वेदोरुगायो वेदोरुगायो विष्णोरराटमसि विष्णोर्नाटमसि
विष्णोरगाटमसि विष्णोः पृष्ठमसि विष्णोः पृष्ठमसि विष्णोः पृष्ठमसि विष्णोष्णप्रेस्थो विष्णोस्त्वप्रेष्ठो विष्णोस्त्वप्रेष्ठो ಪ್ರೇಸ್ಥೋ ಹಾ ಅದೇ ಪ್ರೇ ಎಲ್ಲಿ ಎರಡು ಗೀಟ್ ಇದೆಯೋ ಅಲ್ಲಿ ಅದು ಆ ಆ ಈ ಎಲ್ಲಿ ಯಾವ ತರ ಬಂದಿದೆಯೋ ಅದು ಇಲ್ಲಿ ಪ್ರೇ ಅನ್ನೋದಕ್ ಬಂತು. ಅಲ್ಲಿ ಪ್ರಚೋದಯ ಆತ್ ಯಾ ಎರಡು ಗೀಟ್ ಇತ್ತು. ಪ್ರಚೋದಯ ಆತ್ ಮೇಲ್ಗಡೆ ಸೆಕೆಂಡ್ ಲೈನು ಹಾ ರಣ್ ಗೀಟ್ ಇಕ್ರ ಪಡುತ್ತಾತ್ಲೆ ಅದು ಹೇಳ್ಬೇಕವಾಗ ವಿಷ್ಣು ರಟಾಮಸಿ ವಿಷ್ಣು ಪೃಷ್ಠಮಸಿ ಇಕ್ಕದೆ ಹೇಗೆ ಇತ್ಲೆ ಜೆರಾಕ್ಸ್ பண்ணிದ್ಲ ರಂಡಿಗನ್ನ ತಗೊಂಬ ನೋಡೋಣ. ಇದು ಯಾವ ಪುಸ್ತಕದಿಂದ ಅದೇ ಈಗ ನಿಂಗೆ ಕೊಡ್ತೀನಿ ಅದೇ. ಓಹೋ ಸರಿ, ನಾನು ಹಾಕೊಡ್ತೀನಿ ಆಮೇಲೆ. ಅದೇ. ಸರಿ, ಗಮನ ಇದ್ ಮಾಡಿ ಹೇಳಿ. ವಿಷ್ಣು ರರಾಟಮಸಿ ವಿಷ್ಣು ಪೃಷ್ಠಮಸಿ ವಿಷ್ಣೋಷ್ಣ ಪ್ರೇಸ್ಥೋ ವಿಷ್ಣು ಸ್ಯೂರಸಿ ವಿಷ್ಣು ಧ್ರುವಮಸಿ ವೈಷ್ಣವಮಸಿ ವಿಷ್ಣವೇ ತ್ವಾ ತದಸ್ಯ ಪ್ರಿಯಂ ಅಭಿಪಾಥೋ ಅಶ್ಯಾಂ ನರೋ ಯತ್ರ ದೇವಯವೋ ಮದಂತಿ ಉರುಕ್ರಮಸ್ಯ ಸಹಿ ಬಂಧುರಿತ್ಥಾ ವಿಷ್ಣು ಪದೇ ಪರಮೇ ಮಧ್ವ ಉತ್ಸಾಹ ಪ್ರತದ್ವಿಷ್ಣುಸ್ತವತಿ ವೀರ್ಯಾಯ ಭೃಗೋ ನ ಭೀಮಃ ಕುಚರೋ ಗಿರಿಷ್ಠಾಃ ಯಸ್ಯೋರುಷುತ್ಸ್ತಿಷು ವಿಕ್ರಮಣೇಷು ಅಧೀಕ್ಷಯಂತಿ ಭುವನಾನಿ ವಿಶ್ವಾ ಪರೋ ಮಾತ್ರಜ ತನುವಾವೃಧಾನ ನತೇ ಮಹಿತ್ವಂ ಅನ್ವಶ್ನುವಂತಿ ಉಭೇತೆ ವಿದ್ಮರಜಸಿ ಪೃಥಿವ್ಯಾ ವಿಷ್ಣು ದೇವತ್ವಂ ಪರಮಸ್ಯ ವಿತ್ಸೆ ವಿಚಕ್ರಮೇ ಪೃಥಿವೀಮೇಷ ಏತಾಂ ಕ್ಷೇತ್ರಾಯ ವಿಷ್ಣುಃ
क्षेत्राय विष्णुः मनुषे दशस्यन् मनुष्ये दशस्यन् ध्रुवासो अस्य कीरयोजनासः ध्रुवासो ध्रुवासो अस्य कीरयोजनासः पुरुक्षितिगम् पुरुक्षितिगम् सुजनिमाचकार सुजनिमाचकार त्रिर्देवः पृथिवी त्रिदेव पृथिवी त्रिदेव पृथिवी मेष एताम् मेषयेताम् मेषयेताम् विचक्रमे विचक्रमे शतर्च सम्महित्वा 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 प्रविष्णुरस्तु प्रविष्टरस्तु तव सस्तवीयान् तव सस्तवीयान् त्वेषगह्यस्य स्थविरस्य नाम स्थविरस्य नाम अतो देव अवन्तु नः अतो देव अवन्तु नः अतो देव अवन्तु नः यतो विष्णुर्विचक्रमे यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निधदे पदम् समूढमस्य आगं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यत विष्णो कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णो परमं पदम् विष्णोः तद्विष्णोः परमं पदगम् सदा पश्यन्ति सूरयः दिवि वचक्षुरा ततम् तद्विप्रासो विपन्यवः जाग्रभागं सस्समिन्धते विष्णोर्यत् परमं पदम् पर्याप्त्य अनन्तरायाय
अनन्तराय सर्वस्तोमोतिधात्रः उत्तममहर्भवति उत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेन आप्नोति सर्वमेव तेनाप्नोति सर्वं जयति सर्वं जयति ಹಿಂದಿನ ನೋಡು ಪೇಜ್ ನಂಬರ್ 5 ಬಿಟ್ಟಲ್ಲ ಟೇಕ್ ನಿಧಾನ slowly you take out fifth page see the page number ಮೇಲೆ ಟಾಪ್ ಅಲ್ಲೇ ಶುರು ಬಿಡಂಗೋ ಸಹಸ್ರಶೀರ್ಷ ಪುರುಷಃ ಅತ್ಯತಿಷ್ಠದಶಾಂಗುಲಂ पादोऽस्य विश्वभूतानि त्रिपादूर्ध्वस्तैः पुरुषः पादोऽस्येहा भवत् पुनः ततो विश्वजगतामत् तस्मात् विरडजायत विरजो अधिपुरुषः स जातो अत्यरिच्यतम् पश्चात् भूमिमतो पुरः यत्पुरुषेण अभिषाः देवायज्ञमन्मतः वसन्तो अस्यास्मि राज्यम् ग्रीष्मैर्द्वैशरद्भिः सप्तास्यासन् परितयः त्रिसप्त समिदः कृताः देवायज्ञं तन्मानाः अबद्धन् पुरुषं पशुम् तं यज्ञं बर्हिषि प्रोक्षन् तस्माद्यज्ञाः सर्वभूतः संवृतं पुरुषराज्यं पशुगस्तागश्चक्रेण आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वभूतः सामान्यज्ञे चन्द्रांसि यज्ञे तस्मात् जायत तस्मादश्वाः जायन्त एके गावो तस्मात् जाता अजावयः यत्पुरुषं यदुः प्रतिरागसल्पयन् मुखं किमस्य बाहुरूपादमुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पद्मादं शूद्रो अजायत
चंद्रमा मनसो जातः चंद्रमा मनसो जातः चंद्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाननिश्च प्राणाद्वायुरजायत नमस्कामसीरन्तरिक्षम् शीर्षोऽध्यो समवर्तत अभ्यां भूमिर्दिशः श्रोत्रात् कल्पयन् वेदामेकं पुरुषं मातम् आदित्यमनन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवस्ते शक्रः प्रसिद्ध्वान् प्रतिशस्त्रतस्रः तमेवं विद्वानवतर्य भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेन नाकं महिमानः सचिन्ते यत्र पूर्वे साध्या सन्ति देवाः पूरुषः पुरोग्रतो जायत कृतो कल्पयन्नासन् द्वे च जायावधि पूरुषः अन्यत्र पुरुषः अभ्यः सम्भूत पृथिव्यै तसाच्च विश्वकर्मणः समप्रदादि तस्य दशरूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदामेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृतैर्भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्त वेदसः पदमिच्छन्ति वेदसः पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो नमो यो देवेभ्यो नमो रुचाय ब्राह्मणे रुचं ब्राह्म्यं जनयन्तः देव अग्रे ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देव असन्मषे ईशते लक्ष्मीश्च पत्न्यौ औरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनुष्याण अहं मनुष्याण सर्वं मनुष्याण जायते वशे सप्त च नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयासं कर्णयो श्रुतं माच्योढ्वं ममामुष्यवो हरिः ओम श्रीकृष्णार्पणमस्तु। சொன்னா வரணும் பிராக்டிஸ் பண்ணாலே Ino Shevki, Endre.